श्रीमद्भागवते महापुराणे पंचमस्कन्धे अथ एकोनविंशोऽध्यायः। श्रीशुक उवाच किं पुरुषे वर्षे भगवन्तमादिपुरुषं लक्ष्मणाग्रजं सीताभिरामं रामं तच्चरणसन्निकर्षाभिरतः परमभागवतो हनुमाने सह किं पुरुषैः अविरतभक्तिरूपास्ते आर्ष्टिशेनेन सह गन्धर्वैः अनुगीयमाणां परमकल्याणीं भर्तृभगवत्कथां समुपशृणोति स्वयं चेदं गायति। ओं नमो भगवते उत्तमश्लोकाय नमः आर्यलक्षणशीलव्रताय नमः उपशिक्षितात्मन उपासितलोकाय नमः साधुवादनिकषणाय नमो ब्रह्मण्यदेवाय महापुरुषाय महाराजाय नमः इति। यत्तद्विशुद्धानुभवमात्रमेकं स्वतेजसाध्वस्तगुणव्यवस्थं प्रत्यक्प्रशान्तं सुधियोपलम्भनं ह्यनामरूपं निरहं प्रपद्ये। मर्त्यावतारस्त्विह मर्त्यशिक्षणं रक्षोवधायैव न केवलं विभोः कुतोऽन्यथा स्याद्रमतस्व आत्मनः सीताकृतानि व्यसनानीश्वरस्य न वै स आत्मात्मवतां सुहृत्तमः सक्तस्त्रिलोक्यां भगवान् वासुदेवः न स्त्रीकृतं कश्मलमश्नुवीत न लक्ष्मणं चापि विहातुमर्हति न जन्मनूनं महतो न सौभगं न वाङ्न बुद्धिर्नाकृतिस्तोषहेतुः तैर्यद्विसृष्टानपि नो वनौकसः चकार सख्ये बत लक्ष्मणाग्रजः सुरोऽसुरो वाप्यथ वानरो नरः सर्वात्मना यः सुकृतज्ञमुत्तमं भजेत रामं मनुजाकृतिं हरिं य उत्तराननयत्कोसरान्दिवमिति। भारतेऽपि वर्षे भगवान् नरनारायणाख्य आकल्पान्तमुपजितधर्मज्ञानवैराग्यैश्वर्योपशमो परमात्मोपलम्भनमनुग्रहाय आत्मवतामनुकम्पया तपोव्यक्तगतिश्चरति। तं भगवान् नारदो वर्णाश्रमवतीभिः भारतीभिः प्रजाभिर्भगवत्प्रोक्ताभ्यां सांख्ययोगाभ्यां भगवदनुभावोपवर्णनं सावर्णेरुपदेक्ष्यमाणः परमभक्तिभावेनोपसरति इदं चाभिगृह्णाति। ओं नमो भगवते उपशमशीलाय उपरतानात्म्याय नमो किञ्चन वित्ताय ऋषिहृदभाय नरनारायणाय परमहंस परमगुरवे आत्मारामाधिपतये नमो नम इति। गायति चेदं कर्तास्य सर्गादिषु यो न बध्यते न हन्यते देहगतोऽपि दैहिकैः द्रष्टुर्न दृग्यस्य गुणैर्विदूष्यते तस्मै नमो सक्तविविक्तसाक्षिणे। इदं हि योगेश्वरयोगनैपुणं हिरण्यगर्भो भगवान् जगादयते यदन्तकाले त्वयि निर्गुणे मनो भक्त्या दधीतोज्झितदुष्कले वरः यथैः कामुष्मिककामलम्पटः सुतेषु दारेषु धनेषु चिन्तयन् शङ्केतविद्वान् कुकले वरात्ययाते यस्तस्य यत्नश्रम एव केवलं तन्नः प्रभो त्वं कुकरे वरार्पिताम् त्वन्माययाहं ममतामधोक्षजा भिन्द्यामयेनाशु वयं सुदुर्भिदां विधेहि योगं त्वयि न स्वभावमिति। भारतेऽप्यस्मिन् वर्षे सरिच्छैलाः सन्ति बहवो मलयो मङ्गलप्रस्थो मैनाकस्त्रिकूटऋषभः कूटकः कोल्लकः सह्यो देवगिरिः ऋष्यमूकः श्रीशैलो वेङ्कटो महेन्द्रो वारिधारो विन्ध्यः शुक्तिमान् ऋक्षगिरिः पारियात्रो द्रोणश्चित्रकूटो गोवर्धनो रैवतकः ककुभो नीलो गोकामुख इन्द्रकीलः कामगिरिरिति चान्ये च शतसहस्रशः शैलास्तेषां नितम्बप्रभवा नदा नद्यश्च सन्त्यसङ्ख्याताः। एतासामपो भारत्यः प्रजानामभिरेव पुनन्तीनामात्मना चोपस्पृशन्ति। चन्द्रवसा ताम्रपर्णी अवटोदा घृतमाला वैहायसी कावेरी वेणी पयस्विनी शर्करावर्ता तुङ्गभद्रा कृष्णा वेण्या भीमरथी गोदावरी निर्विन्ध्या पयोष्णी तापी रेवा सुरसा नर्मदा चर्मण्वती सिन्धुरन्धः शोणश्च नदो महानदी वेदस्मृतिः ऋषिकुल्या त्रिसामा कौशिकी मन्दाकिनी यमुना सरस्वती दृषद्वती गोमती सरयू रोधस्वती सप्तवती सुषोमा शतद्रुश्चन्द्रभागा मरुद्वृधा वितस्ता असिक्नी विश्वेति महानद्यः।
अस्मिन्नेव वर्षे पुरुषैः लब्धजन्मभिः शुक्ललोहितकृष्णवर्णेन स्वारब्धेन कर्मणा दिव्यमानुषनारकगतयो बह्व्य आत्मन आनुपूर्व्येन सर्वाह्येव सर्वेषां विधीयन्ते यथा वर्णविधानमपवर्गश्चापि भवति योऽसो भगवति सर्वभूतात्मन्यनात्मे अनिरुक्ते अनिलयने परमात्मनि वासुदेवे अनन्यनिमित्तभक्तियोगलक्षणो नानागतिनिमित्ताविद्याग्रन्थिरन्धनद्वारेण यदा हि महापुरुषपुरुषप्रसङ्गः एतदेव हि देवा गायन्ति अहो अमीषां किमकारिशोभनं प्रसन्न एषां स्विदुतः स्वयं हरिः यैर्जन्मरभ्यं नृषु भारताजिरे मुकुन्दसेवोपैकं स्पृहाहिनः किं दुष्करैर्नः क्रतुभिस्तपोव्रतैः दानादिभिर्वाद्विजयेन फल्गुणा न यत्र नारायणपादपङ्कजस्मृतिप्रमुष्टातिशयेन्द्रियोत्सवात् कल्पायुषां स्थानजयात् पुनर्भवात् क्षणायुषां भारतभूजयो वरं क्षणेन मर्त्येन कृतं मनस्विनः सन्यस्य संयान्त्यभयं पदं हरेः न यत्र वैकुण्ठकथा सुधाभगा न साधवो भागवतास्तदाश्रयाः न यत्र यज्ञेशमखामहोत्सवाः सुरेशलोकोऽपि न वै ससेव्यतां प्राप्ता नृजातिं त्विह ये जजन्तवो ज्ञानक्रियाद्रव्यकलापसम्भृतां न वैयतेरन्न पुनर्भवायते भूयो वनौका इव यान्ति बन्धनं यैः श्रद्धया बर्हिषि भागशो हविः निरुक्तमिष्टं विधिमन्त्रवस्तुतः एकः पृथङ् नामभिराहुतो मुदा गृह्णाति पूर्णस्वयमाशिषां प्रभुः सत्यं दिशत्यर्थितमर्थितो नृणां नैवार्थदो यत्पुनरर्थितायतः स्वयं विधत्ते भजतामनिच्छताम् इच्छाभिधानं निजपादपल्लवं यद्यत्र न स्वर्गसुखावशेषितं स्विष्टस्य सूक्तस्य कृतस्य शोभनं तेनाजनाभे स्मृतिमज्जन्मनः स्यात् वर्षे हरिर्यद्भजतां शन्तनोति श्रीशुक उवाच जम्बूद्वीपस्य च राजन्नुपद्वीपानष्टौ हैक उपदिशन्ति सगरात्मजीरश्वान्वेषण इमां महीं परितो निखनद्भिः उपकल्पितानि तद्यथा स्वर्णप्रस्थश्चन्द्रशुक्लः आवर्तनो रमणको मन्दरहरिणः पाञ्चजन्यः सिंहलोलङ्केति एवं तव भारतोत्तमजम्बूद्वीपवर्षविभागो यथोपदेशमुपवर्णित इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे एकोनविंशोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।